महोदयः उषा किरण महोदया तु नास्ति, न सन्ति इदानीं। तु उषा किरण सा लिखति, उषा महतो अत्र तु अस्ति सा ईमेल् अस्ति, तत् लिखति। यत् लिखितं भवति तदेव अत्र दृश्यते। परिचयं ददातु भो, उषा महोदया। डॉक्टर उषा महोदया स्वकीयां दूरवाण्याम् अन्म्यूट् कृत्वा एव वक्तुं शक्नुवन्ति भवत्यः। अनम्यूट करो तो। तो सा यंत्रे प्रवीणा न प्रतीयते। अस्तु महोदय, प्रारम्भं कुर्मः महोदय अद्य। करोतु, कोऽपि आगतः आसीत् पुनः गतः। निवेदयामि इदानीं महोदय। अद्यतनं मङ्गलाचरणं कर्तुम् अहं श्रीमतीः ऋचा चौधरी महोदयाः सादरं निवेदयामि। एताः महोदयाः स्वकीयम् अध्ययनं रांची विश्वविद्यालयतः एव विद्यावारिधि इत्यादिकं सर्वं कृतवत्यः सन्ति। इदानीं देहल्यां निवसन्ति। सम्प्रति अहं महोदयां निवेदयामि। महोदयः। प्रणाम सर। ओम सहना भवतु, सहनो भुनक्तु, सह वीर्यं कर्वावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांतिः शांतिः शांतिः। इदानीं धन्यवादाः महोदयाः। सम्प्रति अहम् अस्यां 10-रूप्यकक्षायाम् अद्यतनव्याख्यानस्य कृते अहम् आचार्यान् महोदयान् सादरं निवेदयामि। महोदयाः। भवतु। शोभनं ऋचा। अस्तु। जी धन्यवाद सर। सम्प्रति नायक विवेचनं प्रचलति। अधुना पर्यन्तम् अस्माभिः दृष्टं यत् केन प्रकारेण नायके के सामान्याः गुणाः भवेयुः। नेता विनीतो मधुरस्त्यादि इत्थं यदासीत् तत्र नायकस्य कृते सामान्याः गुणाः उक्ताः सन्ति। तदनन्तरं दशरूपकारेण धनञ्जयेन नायकस्य चतुर्धा विभाजनं कृतमस्ति। अत्रैव केवलं नास्ति, भरतस्य नाट्यशास्त्रे अपि चतुर्धा एव भेदः कृतः अस्ति। ते सन्ति धीर ललित, धीर प्रशांत, धीरोदात्त, धीरोद्धत भेदेन चत्वारः। तेषां निर्धारणं विवेचनं कृतमस्ति। यद्यपि अहम् उक्तवान् यत् एभिः चतुर्भिः भेदैः दशरूपकाणां नायक विवेचनं भवितुं नार्हति। यतोहि अत्र तु दशरूपकम् अस्ति, अत एव दशरूपकाणां विवेचनम् अस्ति। तर्हि दशरूपकदृष्ट्या नायकानां प्रकाराणां निरूपणम् आवश्यकम् आसीत् धनञ्जयेन।
अस्तु, यदा ते भेदा दशरूपकस्य ते भेदा आगमिष्यन्ति तस्मिन् समये पुनः तस्मिन् विषये विचारः भविष्यति। अस्तु, तर्हि इत्थं चत्वारः नायकस्य प्रकाराः भेदाः वा परिगणिताः सन्ति। तत्र कथं धीर्ललितः भवति, निश्चिन्तः कलासक्तः भवति, धीरप्रशान्तः शान्तः यः भवति, शान्तभावनया युक्तः भवति, पुनश्च धीरोदात्तः यः भवति स एव महत्वपूर्णः अस्ति। तत्र प्रायः सर्वेपि उत्कृष्टाः गुणाः विराजन्ते। पुनश्च धीरोद्धतः यः भवति तत्र दर्पस्य मात्सर्यस्य मायायाः एते सर्वेपि दुर्गुणाः तत्र विराजन्ते। सः चलश्चण्डः विकथनः इत्यादि रूपेण तस्य निरूपणं जातमासीत्। अस्तु, अधुना प्रसंगतया दशरूपकारेण श्रृंगारदृष्ट्या ये नायकाः भवन्ति ते कतिविधाः भवन्ति इत्यस्य विवेचनं कृतमस्ति। वस्तुतः अत्र केवलं श्रृंगारदृष्ट्या अर्थात् श्रृंगार रसदृष्ट्या ये नायकाः भवन्ति ते कति प्रकारकाः भवन्ति अस्य विवेचनम् अत्र क्रियते। तत्र प्रारम्भे अस्ति स दक्षिणः शठो दृष्टः पूर्वां प्रत्यन्यया हितः। अत्र श्रृंगारी नायकानां त्रयः भेदाः परिगणिताः सन्ति। अत्र अस्ति सः अर्थात् सः श्रृंगारी नायकः, सर्वनाम रूपेण सः अस्ति। तर्हि सः श्रृंगारी नायकः अर्थात् श्रृंगार रसान्विते रूपके यः नायकः भवति सः अपि त्रिविधः भवति इति प्रारम्भे अस्ति। पुनः एकस्य अग्रे विवेचनमस्ति। तर्हि सः श्रृंगारी नायकः दक्षिणः शठः धृष्टः, त्रिविधः, दक्षिणः शठः पुनश्च धृष्टः। अत्र एतस्मिन् विषये अग्रे उक्तमस्ति पूर्वां प्रत्यन्यया हितः। पूर्वां प्रति अन्यया हितः। अन्यया अर्थात् या नायिका अस्ति, पूर्वा नायिका अस्ति या अर्थात् या प्रथमतया विवाहिता अस्ति ततः भिन्नया अन्यया हृतः अर्थात् तस्य हरणं कृतः इति। तस्य अर्थात् नायकस्य। श्रृंगारी नायकः यः भवति तस्य अन्यया अर्थात् अन्य नायिकया सः हृतः भवति। हृतः भवति अर्थात् चोरितः न भवति, परन्तु तस्य हृदयं तया चोरितं भवति इति भावः अत्र अस्ति। कं प्रति तो पूर्वां प्रति। तो प्रथम नायिका या अस्ति तया भिन्नतया अन्यया या भवति हृता भवति तादृशः यः नायकः भवति सः त्रिविधः अस्ति दक्षिणः शठः धृष्टश्च। तर्हि दक्षिणः यः भवति सः कीदृशः भवति एतस्मिन् विषये अग्रे अस्ति।
दक्षिणोस्याम सहृदयः, यः दक्षिणः नायकः भवति सः अस्याम, अस्याम अर्थात पूर्वायाम, या पूर्वा नायिका अस्ति, प्रधाना या नायिका अस्ति, प्रथमा वा नायिका या अस्ति, तस्यां नायिकायाम् अपि सहृदयः एव भवति। अर्थात या अन्याः सर्वाः नायिकाः सन्ति तान् प्रति समान रूपेण यः व्यवहारं करोति। यथा दशरथस्य उल्लेखं कर्तुं वयं शक्नुमः। परन्तु अग्रे गत्वा किं कैकेयीं प्रति सः किमपि वरं दत्तवान् आसीत्, अत एव कैकेयी रामस्य कृते 14 वर्षाणां वनवासादिकं याचितवती। परन्तु सामान्यतया सः दशरथः यः आसीत् सः तिस्रः याः नायिकाः आसन् तिस्रः प्रति सामान्य भावेन विराजमानः आसीत् इति वक्तुं शक्यते। तर्हि एतादृशः यः नायकः भवति सः भवति दक्षिणः। दक्षिणः अस्यां सहृदयः, अस्याम् अर्थात पूर्वस्यां सहृदय भावेन विराजमानो भवति। अर्थात अन्यस्वपि सः सहृदय रूपेण व्यवहारं करोति, व्यवहरति इति। तर्हि प्रथमः अभवत् दक्षिणः, द्वितीयः अभवत् शठः, गूढ विप्रकृत छठः, गूढ विप्रियकृत, विप्रियकृत शठः, विप्रियकृत त इत्यस्य च अभवत्, श इत्यस्य छ अभवत्। केन सूत्रेण? महोदय सस् छोटी इति। सस् छोटी इति सूत्रेण, सम्यक्। तर्हि पूर्वं तु भवति स्तोश्चुनाश्चु, तदनन्तरं सश्चोटी। तर्हि सश्चोटी इति सूत्रेण अत्र कृत् छठः, छठः गूढ विप्रियकृत शठः, सः शठः यः भवति सः विप्रियकृत, विप्रियं करोति, अप्रियं करोति। केन प्रकारेण करोति अप्रियं? गूढभावेन, गुप्तभावेन, रहस्यात्मक रूपेण। अर्थात या प्रथमा नायिका भवति तां प्रति सः इत्थं व्यवहरति यत् सा जानीयात् एव नहि। सम्प्रति चलच्चित्राणि इत्थम् आगच्छन्ति, भवन्तः सर्वे अपि दृष्टवन्तः स्युः। एकः नायकः अस्ति, सः त्रिभिः नायिकाभिः सह एकवारमेव प्रेम प्रदर्शनं करोति। तत्र सः केन प्रकारेण शठतां कृत्वा तत्र रहस्यात्मकतां स्वीकरोति, परन्तु अन्ते गत्वा सः निगृहीतः भवति। तर्हि इत्थं भवति, परन्तु यावत् पर्यन्तं न भवति तावत् पर्यन्तं सः शठरूपेण विप्रियकृत भवति, अप्रियं करोति। तत् अप्रियकार्यं केन प्रकारेण करोति तद्विषये उक्तमस्ति यत् गूढभावेन, रहस्यात्मकभावेन, गुप्तभावेन, प्रच्छन्नभावेन सः इत्थं करोति। तादृशः यः शृङ्गारी नायकः भवति सः भवति शठः इति। अस्तु, अग्रे अस्ति धृष्टः। धृष्टः, दृष्ट इति शब्देनैव अधुना अस्माकं हिंदी भाषायां लोकभाषायां च धीठ इति शब्दः अस्ति। सः धीठ भवति, धृष्टः भवति, करोमि
किं करिष्यति तर्हि एतादृशः यः नायकः भवति शृङ्गारी नायकः सः उच्यते धृष्टः इति तस्य लक्षणमत्र दशरूपकारेण दत्तमस्ति व्यक्ताङ्गवैकृतो दृष्टा सः व्यक्त अंगवैकृतः अंगे विकृतिं व्यक्तं कृत्वा विराजते या अपरा नायिका तस्याः प्रति तस्य प्रति तं प्रति तस्य प्रति नहीं तं प्रति यदि किमपि एतादृशं कार्यं कृतवती येन प्रतीतः भवति यः एषः तया नायिकया सह सम्बद्धः आसीत् तस्य ज्ञानं पूर्वा नायिका प्रथमा नायिका जानाति तथापि सः कथयति यत् हाँ अहं कृतवान् इति तर्हि एतादृशः यः भवति सः भवति धृष्टः अस्य उदाहरणानि अत्र सन्ति भवन्तः सर्वे यथा वसनम् अस्य उदाहरणादिकं पश्यन्ति तत्र उदाहरणेषु तेषां शृङ्गारी नायकानां स्पष्टीकरणं भविष्यति अस्तु तर्हि इत्थं दक्षिणः दृष्टः शठः च इत्थं शठः सर्वोपरि अस्ति दृष्टः मध्यमः अस्ति दक्षिणः सामान्यः अस्ति इत्थं दक्षिणः शठः दृष्टश्च अधुना शृङ्गारी नायकस्य एकः अन्यः यः भेदः अस्ति स एव सर्वाधिकः प्रशंस्यः अस्ति सः अस्ति अनुकूलस्त्वेकनायिकः एकनायिका यस्य एका एव नायिका भवति तादृशः यः नायकः अस्ति सः एकनायिकः सम्प्रति अस्माभिः रामायणं दृष्टं रामायणे किम् अभवत् सीतायाः परित्यागः अभवत् तदनन्तरं सः अश्वमेधयज्ञाय प्रवृत्तो अभवत् रामः परन्तु अश्वमेधयज्ञः सपत्नीकः एव भवेत् पत्नी इति शब्दस्य निर्माणे पाणिनिः कथयति किं कथयति कोऽपि वदेत् पत्नी इति शब्दस्य निर्माणं तत्र एकं सूत्रम् अस्ति नास्ति पत्युर्नो यज्ञसंयोगे इति सूत्रमस्ति पत्नी शब्दस्य निर्माणे अस्ति किं द्युः नो यज्ञसंयोगे अर्थात् यज्ञस्य आचरणार्थं पत्न्याः अनिवार्यता भवति अत एव पत्नी कथ्यते यतो हि सा यस्य सम्पादने सहकर्मिणी रूपेण विराजते अत एव पत्न्यो यज्ञसंयोगे इति तत्र उक्तमस्ति अस्ति यत् उक्तवन्तः यदुना तु सीता अस्ति अशुभमेधयज्ञः भविष्यति तदनन्तरं पदं
कृतवन्तः तत् रामः द्वितीयं विवाहं करिष्यति तदनन्तरं या विवाहिता भविष्यति तया सह एषः अश्वमेध यज्ञं करिष्यति परन्तु रामः उक्तवान् नाहं कयापि सह पुनः विवाहं करिष्यामि इत्थं सः उक्तवान् यत् अहं तां विनैव यज्ञं करिष्यामि अतएव तादृशः यः नायकः भवति सः भवति अनुकूलः अनुकूलस्तु एक नायिका एका एव नायिका यस्य भवति तादृशः शृङ्गारी नायकः अनुकूलः इति कथ्यते तदनन्तरं किं जातम् तदनन्तरम् अभवत् किं यत् सुवर्णमयी सीता निर्मिता अभवत् तया सह उपविश्य अथवा तां तत्र स्थापयित्वा सः अश्वमेध यज्ञस्य सम्पादनं कृतवान् इत्थं रामः यः अस्ति सः दक्षिणनायकः भविष्यति यतोहि दक्षिणः तु तदनुकूलस्तु एक नहीं दक्षिण नहीं अनुकूला अनुकूलस्तु एक नायिका एका एव नायिका यस्य भवति तादृशः यः शृङ्गारी नायकः भवति सः अनुकूलः इति कथ्यते इत्थं शृङ्गारी नायकानां चत्वारः भेदाः उक्ताः सन्ति दक्षिणः धृष्टः शठः अनुकूलश्च विवेचनं बहु सम्यक् बहु स्पष्टमेव अस्ति अतएव अग्रे सरामः अधुना नायकस्य सहायकाः के भवन्ति केन प्रकारेण भवन्ति अस्य विवेचनम् अधुना धनञ्जयः करोति नायकस्य ये सहायकाः भवन्ति ते पताका नायकस्त्वन्यः पीठमर्दो विचक्षणः तस्यैवानुचरो भक्ता किञ्चित् मुदश्च तद्गुणैः तर्हि सर्वप्रथमं सहायकेषु नायकस्य सहायकेषु ये भवन्ति तेषु सर्वप्रथमं भवति पताका नायकः पताका इत्यस्य लक्षणं वयं जानीमः कथावस्तुनः भेदनिरूपणे सर्वप्रथमं अधिकार दृष्ट्या द्वौ भेदौ स्तः आधिकारिकं प्रासंगिकं च आधिकारिकं मुख्या कथा भवति प्रासंगिकं प्रसंगतया प्राप्ता या कथा भवति सा प्रासंगिकी कथा भवति प्रासंगिकी कथा अपि द्विविधा उक्ता अस्ति पताका प्रकरी च पताका भवति या बहुदूर पर्यन्तं मुख्यया कथया सह गच्छति सा कथा कथ्यते पताका कथा पुनश्च मध्ये मध्ये कापि कथा आगच्छति पुनश्च गच्छति परन्तु मुख्यां कथां संवर्धयति तर्हि एतादृशी कथा प्रकरी कथा कथ्यते अतः परन्तु अत्र अस्ति पताका नायकः न भविष्यति यः पताका कथाया अतः प्रासंगिकी कथायां पताका कथाया यः नायकः भवति सः नायकस्य सहायकेषु सर्वप्रमुखः तर्हि सः पताका नायकस्तु अन्यः अर्थात नायकातिरिक्तम् अन्यः नायकः पताका नायकः भवति यस्य अपरं नाम पीठमर्दः अपि उक्तः अस्ति
तस्य नामकरणं कृतमस्ति, तस्य अभिधानम् अस्ति, तस्य अन्या संज्ञा अस्ति पीठमर्दः इति। सः पीठमर्दः यः भवति, पताका नायकः भवति, सः विचक्षणः भवति, सः अतीव बुद्धिमान् ज्ञानी भवति। पुनः सः कीदृशः भवति? तस्यैवानुचरः भक्तः किञ्चित् ऊनश्च तद्गुणैः। सः पताका नायकः अथवा पीठमर्दः कः भवति? तस्यैव अनुचरः भक्तः, तस्यैव, तस्यैव अर्थात नायकस्यैव अनुचरः भवति। अनुचरः कः भवति? अनु पश्चात् चरति यः सः, अनुगमनं यः करोति, अनुचर रूपेण यः भवति, अर्थात यथा स्वामी कथयति तथैव सः कार्यं करोति, अतएव सः अनुचरः इति कथ्यते। तर्हि अनुचरः, तस्यैव अनुचरः भक्तः, यथा सः कथयति तथैव एषः कार्यं करोति, अतएव सः भक्तः। पुनश्च किञ्चित् ऊनश्च तद्गुणैः, तद्गुणैः अर्थात नायकस्य ये गुणाः उक्ताः सन्ति तैः गुणैः किञ्चित् ऊनः, किञ्चित् मात्रायामेव ऊनः भवति। ऊनः अर्थात तेन किञ्चित् लघु रूपेण भवति। अतः ऊन शब्दः यः अस्ति तेनैव ऊनविंशतिः, विंशतितः ऊनम्, अतएव ऊनविंशतिः अर्थात 19 इत्यस्य कृते ऊनविंशतिः अपि प्रयोगः भवति। ऊनत्रिंशत्, त्रिंशत्तः किञ्चित् न्यूनम्, ऊनत्रिंशत्, ऊनचत्वारिंशत्, ऊनपञ्चाशत्, ऊनषष्टिः, ऊनसप्ततिः इत्थं गणनायाम् ऊन शब्दस्य व्यवहारः भवति। तर्हि ऊनः, ऊनः अर्थात न्यूनः, तर्हि किञ्चित् न्यूनः, सोऽपि अतीव गुणयुक्तः भवति। पताका नायकः अपि बहु उत्कृष्टता युक्तः भवति, सोऽपि नायकवत् एव गुणवान् भवति, परन्तु तेन किञ्चित् ऊनः भवति। अतः नायकवत् सोऽपि महत्वपूर्णः भवति। तर्हि इत्थं पताका नायकः यः भवति सः पीठमर्दः उच्यते, तस्य अपरम् अभिधानम् अस्ति पीठमर्दः। सः विचक्षणः भवति, अतीव ज्ञानी भवति, तस्यैव अनुचरः भवति, तस्य अर्थात मुख्यस्य नायकस्य सः अनुचरः भवति, पुनश्च तस्य भक्तः भवति। तदनन्तरं सः कीदृशः भवति? किञ्चित् ऊनश्च तद्गुणैः, तद्गुणैः नायकस्य ये गुणाः उक्ताः सन्ति तैः गुणैः किञ्चित् एव, किञ्चित् मात्रायामेव सः ऊनः भवति, न्यूनः भवति। तर्हि एषः अस्ति पताका नायकः। अग्रे अस्ति अन्ये ये सहायकाः सन्ति, तेषु एकविद्यो विचश्चान्यो हास्यकृत् च विदूषकः। द्वयोः एकत्रैव उल्लेखः अत्र जायते। एक विद्या विटः, यः विटः भवति, विट् नामकः यः नायकस्य सहायकः भवति, सः कीदृशः भवति?
तत्र उक्तमस्ति दशोपकारेण यत् सः एकविद्यः भवति, अर्थात एकां विद्यां जानाति यः सः एकविद्यः। विद्यां विद्यायाः भेदाः भिन्न भिन्न रूपेण सन्ति। यत् कति विद्याः सन्ति, विद्यायाः विवेचनं यथा सूत्रनीतौ अस्ति तथा कुत्रापि मया न दृष्टमस्ति। शुक्राचार्येण विद्यानां विवेचनं विस्तरेण कृतमस्ति। न कथयति सः या विषये तु वयं भेदं कर्तुं समर्थः, परन्तु कलास्त्वनन्ता, कलानां वर्गीकरणं कर्तुं न शक्यते। यद्यपि वात्स्यायनेन चतुष्षष्टिः कलाः उल्लिखिताः सन्ति, परन्तु केवलं चतुष्षष्टिः एव कलाः न भवन्ति, बह्व्यः कलाः भवन्ति। तत्र वात्स्यायनेनापि चतुष्षष्ट्यतिरिक्तम् अपि कलानां परिगणनं कृतमस्ति। इत्थं कलास्त्वनन्ताः इति शुक्रनीतौ उक्तमस्ति। परन्तु विद्यायाः कृते कथयति यत् विद्यायाः कृते तु भेदकरणं कर्तुं शक्यते, तस्य परिगणनं कर्तुं शक्यते। परन्तु अत्र किम् उक्तमस्ति यत् विटः एतादृशः भवति, सः एकविद्यायां निपुणः भवति। एकविद्यायां कथं सः निपुणः स्यात्, अर्थात् बहु ज्ञानी न भवति, कामपि एकां विद्यां सम्यक् रूपेण सः जानाति, परन्तु सः नायकेन सह सर्वदैव विराजमानः भवति, तं प्रति किमपि ज्ञानं प्रददाति। विटस्य उल्लेखः तत्र वृक्षकटिके विशेष रूपेण अस्ति। अस्तु, तर्हि विटः कः भवति? एकविद्यः विटः भवति। हास्यकृच्च विदूषकः। विदूषकः कः भवति? सः हास्यकृत्, हास्यं जनयति। मध्ये मध्ये सः हास्यं जनयति, तादृशः भवति विदूषकः। सम्प्रति चलचित्रादिषु विदूषकस्य तादृशः प्रयोगः न दृश्यते यथा पूर्वं चलचित्रादिषु विदूषकस्य व्यवहारः आसीत्। यथा जॉनी वाकर आसीत्, महमूदा आसीत्। एते केवलं हास्योत्पादनार्थम् एव केवलं भवन्ति स्म। अधुना चलचित्रस्य रूपं परिवर्तितं जातमस्ति। नायकाः एव हास्यमपि उत्पादयन्ति, परन्तु पूर्वम् इत्थं नासीत्। तथैव नाटकेष्वपि ये विदूषकाः भवन्ति स्म, ते केवलं हास्योत्पादनार्थम् एव भवन्ति स्म। तेषां विषये विस्तरेण विवेचनमस्ति यत् कथं के विदूषकाः कीदृशाः भवन्ति स्म। अस्माकं विभागे प्रोफेसर् तीर्थोद्भव पाठक महोदयः आसीत्। सः एतस्मिन् विषये एव शोधकार्यं कृतवान् अस्ति यत् नाटकेषु केन प्रकारेण विदूषकाः भवन्ति, कस्मिन् रूपके कीदृशाः विदूषकाः भवेयुः इत्यादि रूपेण विस्तरेण तस्य शोधकार्यमेव विदूषक दृष्ट्या एव तस्य शोधकार्यमस्ति। तर्हि विदूषकः यः भवति सः हास्यकृत् भवति, हास्यं जनयति, हास्यम् उत्पादयति स्म। इत्थं हास्यकृच्च विदूषकः। तर्हि एकविद्या विटः अन्य अन्य सहायकः
एक विद्या यह भवति सः वितः भवति, अहास्योत्पादकः यह भवति सः विदुषः। अधुना यह प्रतिनायकः भवति सः। वस्तुतः अस्माकं रूपकेषु प्रतिनायकस्य उल्लेखः अस्ति, परन्तु साम्प्रतिके काले वयं चलचित्रादिषु प्रतिनायकं न पश्यामः, अपि तु ते खलनायकरूपेण सन्ति। खलः दुष्टः, संस्कृतस्यैव शब्दः खलः इति अस्ति, परन्तु तस्मिन् समये प्रतिनायकः भवति स्म। मम कार्यं मुद्राराक्षसे अस्ति। मुद्राराक्षसे चाणक्यः नायकः अस्ति, परन्तु प्रतिनायकः अस्ति राक्षसः। राक्षसः अपि तथैव उत्कृष्टः तत्र वर्णितः अस्ति। तर्हि अस्माकं रूपकेषु प्रतिनायकस्य तादृशं रूपं नासीत् यथा सम्प्रति खलनायकानां भवति। तथापि अत्र प्रतिनायकस्य यद् विवेचनम् अस्ति सा परिभाषा किञ्चित् खलनायकस्य परिभाषावत् एव प्रतीयते। लुब्धो धीरोद्धतः स्तब्धः पापकृत् व्यसनी रिपुः। अत्र यद् विवेचनम् अस्ति तत्तु खलनायकानामेव लक्षणं प्रतीयते। सः प्रतिनायकः कीदृशः भवति? तत्र दशरूपकारः कथयति। सः लुब्धः भवति, लोभी भवति, धीरोद्धतः भवति। धीरोद्धतस्य लक्षणम् अस्माभिः दृष्टमस्ति। अत एव धीरोद्धतः कः? धीरोद्धतस्य ये गुणाः उक्ताः सन्ति धीरोद्धतनायकस्य, ते गुणाः प्रतिनायकेषु भविष्यन्ति। सः स्तब्धः भवति, इत्थं कार्यं करोति येन स्तब्धता आगच्छति। पापकृत् भवति, पाप कार्यं करोति, व्यसनी भवति, पुनः रिपुः भवति। रिपुः शत्रुः भवति, नायकस्य शत्रुः भवति। अत्र एकः शब्दः आगतः अस्ति व्यसनी। अस्य व्यसनस्य उल्लेखः काव्येषु प्रभूत मात्रायां दृश्यते। अभिज्ञानशाकुन्तले अपि उक्तमस्ति यत् व्यायामः व्यसनम् अस्ति। व्यसनं किम्? व्यस्यति जनान् क्षिपति इति व्यसनम्। जनान् मनुष्यान् यः व्यस्यति अर्थात क्षिपति अधः करोति तत् व्यसनम् इति कथ्यते। व्यसनस्य भेदद्वयं मनुस्मृतौ उक्तमस्ति। तत्र 8 क्रोधज व्यसनानाम् उल्लेखः अस्ति, 10 कामज व्यसनानाम् उल्लेखः अस्ति। कामज व्यसनेष्वेव व्यायामस्य मृगयायाः अपि उल्लेखः अस्ति। मृगया इत्यस्य उल्लेखः तत्र अस्ति। अभिज्ञानशाकुन्तले सम्भवतः अहम् उक्तवान् आसम् व्यायामस्य। व्यायामस्य मृगयाय, मृगया शिकार। तर्हि एते 8 क्रोधज व्यसनानि पुनश्च 10 कामज व्यसनानि इत्थम् 18 व्यसनानि उच्यन्ते। व्यसनं किं? व्यस्यति जनान् क्षिपति अधः इति व्यसनम्। तर्हि व्यसनी यः भवति सः
अधोगामी जायते इति तर्हि इत्थं यः प्रतिनायकः भवति सः व्यसनी अपि भवति। तर्हि इत्थं लुब्धः धीरोद्धतः धीरोद्धतः इत्यत्र धीरोद्धते ये सर्वे दुर्गुणाः पूर्वमुक्ताः सन्ति ते सर्वेपि दुर्गुणाः अत्र भविष्यन्ति। स्तब्धः पापकृत् व्यसनी रिपुश्च इत्थं यः प्रतिनायकः भवति सः एभिः दुर्गुणैः युक्तः भवति। अस्तु, अधुना एकः अन्यत् प्रकरणम् इतः आरभते। अथ सात्विका नायकगुणः। नायकेषु ये सात्विकाः गुणाः भवन्ति सत्त्वसम्भूताः, सत्त्वरजः तमः इति त्रयः गुणाः भवन्ति। तेषु सात्विक गुणैः युक्तः नायकः भवेत् इति अस्माकम् आदर्शः अस्ति। नायकेषु ये गुणाः भवेयुः ते गुणाः उत्कृष्टाः भवेयुः। यदि उत्कृष्टाः भविष्यन्ति तर्हि तत्र सात्विकतायाः भावः भविष्यत्येव। सत्त्वगुण युक्तता तत्र भविष्यत्येव। अतएव सात्विकाः ये गुणाः सन्ति नायकेषु ते गुणाः कीदृशाः भवन्ति। प्रारम्भे नायकेषु सामान्याः गुणाः उक्ताः सन्ति। नायकेषु सामान्याः गुणाः उक्ताः सन्ति। नेता, विनीता, मधुरस्त्यागी इत्यादि रूपेण। परन्तु अत्र उच्यते यत् नायका एभिः सात्विक गुणैः अपि युक्ताः भवेयुः। सात्विकाः गुणाः, सत्त्वसम्भूताः गुणाः, ते सत्त्वसम्भूताः गुणाः के सन्ति एतस्मिन् विषये उक्तमस्ति। शोभा विलासो माधुर्य गाम्भीर्यं स्थैर्य तेजसी ललितौ दार्यमित्यष्टौ सात्विका पौरुषा गुणाः। शोभा विलासः माधुर्यं गाम्भीर्यं स्थैर्यं तेजः ललितम् औदार्यम् इति अष्टौ सात्विका पौरुषाः गुणाः। पुरुषे भवन्ति अतएव पौरुषाः गुणाः। नायकः पुरुषः भवति तर्हि नायके ते पौरुषाः भवन्ति। एते शोभा विलासः माधुर्यं गाम्भीर्यं स्थैर्यं तेज ललितम् औदार्यम्। अत्र स्थैर्य तेजसी समासः अस्ति। समास विग्रहं कुर्यात्। स्थैर्य तेजसी इत्यत्र समास विग्रहः। तेजस्वी शब्द यथा मन मनसी मनसी तेजः तेजसी तेजांसि स्थैर्यं च तेजः च स्थैर्यसी द्वन्द्व समास। स्थैर्यं च तेजः च अतएव द्वन्द्व समासे कृते किं भवति? द्विवचनं जायते
द्वयोः यदि शब्दद्वयमस्ति द्वयमस्ति तदा तत्र समासे कृते द्वित्वं जायते द्विवचनं जायते द्विवचने तेजः इत्येतसा तेजस्य शब्दस्य तेजसि भविष्यति अतएव स्थैर्यतेजसी अर्थात स्थैर्यं च तेजः च तं शोभा विलास माधुर्यं गाम्भीर्यं स्थैर्यं तेजः ललितम् औदार्यम् इत अष्टौ सात्विका पौरुषा पौरुषा पुरुषे पुरुष भूते नाये एते सात्विका गुणा भवन्ति अधुना एकैकस्य विवेचनमस्ति तत्र एते अष्टगुणाः सन्ति तेषां विवेचनं मया बहु विस्तरेण कृतम् खंडात्मकः एकः ग्रन्थः अस्ति कालिदास साहित्य एवं कला तत्र चत्वारः जनाः वयं मिलित्वा कार्यं कृतवन्तः स्मः परन्तु तत्र यत् शाकीयः पक्षः आसीत् तस्य लेखने अहमेव प्रवृत्तः एव शाकीयपक्षदृष्ट्या यत् किञ्चित् तत्र अस्ति तत् मया एव लिखितमस्ति तत्र मया एकः विषयः अपि विस्तरेण प्रतिपादितः अस्ति केवलं दशरूपकदृष्ट्या शोभायालक्ष्यमस्ति मया शोभाया विविधेषु नाट्यशास्त्रीयग्रन्थेषु कामशास्त्रीयग्रन्थेषु शोभाया लक्षणं तमस्ति तेषां लेखं कृत्वा तेषां तुलनात्मकम् अध्ययनं मया तत्र कृतमस्ति अस्तु भवतु तर्हि शोभा नीचे क्रीडाधिके स्पर्धा शोभायां शौर्य दक्षते शोभायां अर्थात शोभा नामके पौरुषे गुणे नायके गुणे किं भवति नीचे क्रीडा ये नीचा भवन्ति तान् प्रति घृणा त्यजन्ति अधिके स्पर्धा ये अधिके निष्ठा सन्ति तै प्रति स्पर्धा अतएव ये छात्राः भवन्ति तेषु मध्ये अहं प्रथमः भवेम अन्यः कोऽपि प्रथमः न भवेत् एतादृशी स्थितिः मनसि भवति सा स्थितिः स्पर्धा इति कथ्यते तत्र किमस्ति तर्हि मित्रं प्रति भावदुर्भावः न भवति परन्तु तत्र परीक्षायाम् अहमेव प्रथमः भवेम तादृशी या स्थितिः भवति सा स्थितिः स्पर्धायाः स्थितिः भवति अतएव यः शोभायां नायकः यः भवति सः नीचान् प्रति घृणाभावनां मनसि रक्षति ये उत्कृष्टाः सन्ति तान् प्रति श्रद्धाभावनां सः स्थापयति यत् अहमपि तथैव भविष्यामि किन्तु उच्चैः प्रति सः मनसि चिन्तयति अहं तथैव भविष्यामि इति तर्हि इदं स्पर्धाभावना
अधिकं शोभाया किं भवति नीचे अधिक स्पर्धा पुनश्च शौर्य शौर्यं च दक्षं च शौर्य दक्षते अत्रापि द्वन्द्वसमासः अस्ति इत्थं स्पा भवति नीचान् नीचैः प्रति घृणा भवति उच्चैः प्रति उत्कृष्टैः प्रति श्रद्धा भावना भवति शूरता च भवति दक्षता च भवति अस्तु अग्रे धैर्या दृष्टिश्च विलासे संस्वस्थितं च शोभायां तु तत्तत् आसीत् अधुना द्वितीयः गुणः अस्ति विलासः विलासे किं भवति गतिः सति या धैर्यगतिः धैर्यसहितगतिः धैर्यसहितगतिः धैर्येण सह भवति दृष्टिश्च पुनः दृष्टिश्च अर्थात गति दृष्टि द्वयोः मध्ये धैर्यं भवेत् अतएव धीरतायाः भावः भवेत् धैर्यं गतौ अपि बोले गतिः अर्थात किमपि कार्यं यत् गतिः भवति कस्मिन्नपि कार्ये गतिः या भवति तस्यां गत्यां धैर्यं भवेत् पुनश्च दृष्टिः अपि तथैव भवेत् अग्रे उक्तमस्ति सस्मितं वचः स्मितपूर्णं वचः भवेत् हास्यपूर्णं वचः भवेत् वस्तुतः स्मित हास्ययोः भेदः अस्ति हास्यस्य कति भेदाः परिगणिताः सन्ति कोऽपि कथयिष्यति चत्वारः हरि ओम् कथयतु राम चत्वारः कोऽपि अन्यः षष्ठ षट् भेदाः के षट् भेदाः सन्ति स्मित हसित विहसित अवहसित अपहसित अतिहसित स्मित इति प्रथमः भेदः भवति तत्र शास्त्रेषु उक्तमस्ति यत् यत्र दन्तपङ्क्तिः न दृश्यते यत्र दन्तपङ्क्तिः न दृश्यते तादृशं हास्यं यद् भवति तत् भवति स्मितं मुस्कान हिन्द्यां वयं कथयामः मुस्की मुस्कान तर्हि स्मित मध्ये किं भवति दन्तपङ्क्तयः नावलोक्यन्ते ततः उपरि इत्थमेव अस्ति स्मित हसित विहसित अवहसित अपहसित अतिहसित अस्माकं शास्त्रेषु उक्तमस्ति अति सर्वत्र वर्जयेत् एव अतिहसितं यद् भवति तन्न भवेत् अतिहास्येनापि जनानां मृत्युः भवति अतएव
इति हास्यम् अपि उचितं न भवति, परन्तु सा स्थिति षष्ठी स्थितिः भवति। इत्थं षट् भेदाः हास्यस्य भवन्ति। अत्र अस्ति किं सस्मितं वचः, तस्य वचः वाणी इत्थं भवेत् यत् प्रतीयेत यत् सर्वदैव सः हास्यं करोति। स्मितं मुखे सर्वदैव स्मित भावना भवेत्, एतादृशं मुखं भवेत् इति उत्कृष्टता स्वीक्रियते। तर्हि इत्थं विलासे किं किं भवति? गतिमध्ये दृष्टिमध्ये च स्थिरता भवति, पुनश्च सः सस्मितं वचः भवति, स्मितपूर्णा वाणी तत्र भवति। अस्तु, अद्य एतावदेव। यदि कोऽपि प्रश्नः स्यात् केषाञ्चन मनसि। ब्रह्मामि सर, अत्र बीटः अस्ति, विदूषकः अस्ति, अत्र नायकस्य सहायकः। तर्हि बीटः खलनायक अति प्रतिनायकस्य सहायकः अस्ति वा नायकस्य सहायकः अस्ति? नायकस्य सहायकः। अत्र सकारः यदा मत्स्यकटके सकारः अस्ति, तस्य सहयोगी बीटः अस्ति। तर्हि तत्र प्रतिनायकस्य सहायकः अभवत्। प्रतिनायकस्य सहायकः जातः। बीटः अस्ति, परन्तु प्रतिनायकस्य सहायकः अस्ति। विदूषकः नायकस्य सहायकः भवति या बीटः प्रतिनायकस्य अपि सहायकः भवितुम् अर्हति? कस्यापि सहायकः भवितुम् अर्हति। इति प्रश्नः। जी नमो नमः आचार्य रामचल। पीठ मर्दः इति शब्दस्य को अर्थः? पीठ मर्दः पीठस्य मर्दनं करोति। पृष्ठभागस्य मर्दनं करोति, अतः पीठमर्दः। न अहं जानामि अस्य प्रकारेण पीठमर्दः कथं क्रियते, कुत्रापि भवति। एका जिज्ञासा अस्ति। यत्र यदा ऊन इति शब्दस्य न्यून इति भावः अस्ति, तो अत्र हिंदी भाषायां सर्वत्र 19, 29, 39, 49 तत्तु संस्कृतमेव स्वीकृतं। संस्कृतस्य तु अस्ति एव। अद्य मया एकः वाट्सएप् मध्ये प्रेषितः अस्ति। सः पत्रकारः अस्ति, चौधरी महोदय, सुधीर चौधरी महोदय। बहु सम्यक्तया सः विवेचनं कृतवान्। तत्र पश्यतु केन प्रकारेण संस्कृतभाषा अस्माकं या अस्ति सा केन प्रकारेण विश्वस्य भाषाणां सा उत्पादिका प्रतीयते। एका इतोपि पत्नी शब्द निर्माणे पाणिनि सूत्रमुक्तम् एकवारं पुनः वक्तव्यम्। पत्युर्नो यज्ञ संयोगे, पत्युर्नो यज्ञ संयोगे, न इति तत्र आगच्छति। तत्र यज्ञ संयोगे इत्यत्र पति शब्देन सह पत्नी इति शब्दस्य निर्माणं भवति। नाहम् एतस्मिन् विषये विस्तरेण जानामि, परन्तु सम्यक्। अन्य कोऽपि? मधुलिका जी, प्रमोद कुमार नाम्ना अस्ति। मम अस्माकं दूरवाणी स्फटिका जाता। प्रतिनायक विषये लिखितमस्ति, लुब्धो धीरोद्धतः स्तब्ध। स्तब्ध किम्? स्तब्ध अर्थात यस्य कार्येण वयं स्तब्धा भवामः इति अस्य स्पष्टता मत्कृते अपि तथा नास्ति यत् कः स्तब्धः इति। महोदय स्तब्ध विषये लिखितमस्ति अहंकारी जिद्दी। अहंकारी जिद्दी लिखितमस्ति। अहंकारी जिद्दी
पूर्वे लिखितमस्ति धीरोद्धता, तो तत्र तु दर्पमात्सर्य भूयिष्ठम् अहङ्कारी तु तत्र अपि अस्ति। अतएव अतएव शब्द इत्यस्य स्वभावः इति अत्र स्पष्टं अस्ति। अत्र लिखितमस्ति अहङ्कारी। अहङ्कारी बहुत शब्दकोशादिषु पश्यामः यदि प्रतिनायकं प्रति लिखितमस्ति व्यसनी, किन्तु दुष्यन्त मृगया व्यसन, दुष्यन्तस्य व्यसन मृगया, तो स तु नायकः, प्रतिनायकः तु नास्ति। तो व्यसन सम्यक रूपेण मतलब अच्छे रूप में लिया जाए कि सः सेनापतिः अस्ति, सः किं कथयति, मिथ्यैवं व्यसनं वदन्ति मृगया एतादृशः व्यायामः अपरः नास्ति इति। सः तु तस्य खण्डनं कृतवान् यत् व्यायामः व्यसनं न मेदश्चेत् किशोरं लघु भवित्युत्थान योग्यं बपुः। वेदश्चेत् भवति इत्थं अस्ति। मेदश्चेत् किशोरं लघु भवित्युत्थान योग्यं। जी यूतम् अस्माकं कृते व्यसनम् अस्ति, परन्तु ग्राह्यं कृते व्यसनं नास्ति। सन्ति कुत्रापि उक्तम् अस्ति, तस्य विरोधः अन्यत्र कृत्वा तस्य समाधानं एते विषयाः आगच्छन्ति, तं विषये प्रश्नः आगच्छति। अधुना शान्तिपाठम्। आं महोदय। प्रश्नस्य उत्तरं प्रणमामि सर। कापि जिज्ञासा न जिज्ञासा नास्ति। शान्तिपाठ आं महोदय। श्रीमत्याः रीचा चौधरी महोदयाः शान्तिपाठं कुर्वन्तु इति निवेदनम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। प्रणाम सर। प्रणमामि महोदय। पुनः मिलामः। नमो नमः। प्रणमामि सर। प्रणमामि सर।